श्री उच्छिष्टगणेशकवचं देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणुदेवे प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जरेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघनाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च छिद्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं लभ्यते अथ वक्ष्यामि देवेश कवचं मन्त्रपूर्वकम् येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरम् त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च पातु मां च करद्वये उच्छिष्टाय च हृदये वह्नि बीजं तथोदरे मायाबीजं तथा कट्यां द्वावोरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च मुमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातो मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं रिद्धिसिद्धिदम् एकान्ते प्रजपेन मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववर्मसुदेवेशे इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाधूर्णितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः
पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसामवदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथ प्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं तु पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परं स्मरणाद्भूतपतित्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातरमध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलेरण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भये जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षस जे भये राक्षसी यक्षिणी क्रूरार शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभते सकल सौख्यं शक्तिपुत्र प्रसादा श्रीहरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनो जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येर सदालापैर्यत्रायुर्व्यवतामिया श्रीवरद गणेश कवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः
कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिदम्। ओम अस्य श्री महागणपति वज्रपञ्जरकवचस्य श्रीभैरवर्षिः गायत्रं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगः। विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवो मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डौ मोदकाशनः द्वैमातरो मुखं पातु चाधरौ पात्वरिन्दनं दन्तान् ममेकदन्तो व्याधवक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावता नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवता दूरो जानो मे पुष्पकदन्तकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नोपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विशर्मातिं तु पयतस्थानं गणेशस्तत सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋतेरुर्भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासु व्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यात्सहस्रारस्तु मध्यमे दन्तमाला दिनान्ते व्यान्निशि पात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवे प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जरेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन
गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च छिद्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं लभ्यते अथ वक्ष्यामि देवेश कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गं बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च पातु मां च करद्वये उच्छिष्टाय च हृदये वह्नि बीजं तथोदरे मायाबीजं तथा कट्यां द्वावोरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च मुमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम् त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं वृद्धिसिद्धिदम् एकान्ते प्रजपेन मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववर्मसुदेवेशे इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पंचमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाधूर्णितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसामवदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथप्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं तु पातु मां
अंतरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परं स्मरणाद् भूतपतित्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम् प्रातरमध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलेरण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भये जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षस जे भये राक्षसी यक्षिणी क्रूरार शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभते सकल सौख्यम शक्तिपुत्र प्रसादा श्रीहरिद्रा गणेश कवचम ईश्वर उवाच शृणु वक्ष्यामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचम देवी गणेशस्य मनो जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडा ज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येर सदालापैर्यत्रायुर्व्यवतामिया श्रीवरद गणेश कवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिदम् ओम अस्य श्री महागणपति वज्रपञ्जर कवचस्य श्रीभैरव ऋषिः गायत्रं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपति वज्रपञ्जर कवचपाठे विनियोगः विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवो मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डौ मोदकाशनः द्वैमातरो मुखं पातु चाधरौ पात्वरिन्दनं दन्तान् ममेकदन्तो व्याधवक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावता नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं
प्रद्युम्नो मेवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवता दूरो जानो मे पुष्पकदन्तकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नोपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विशर्मातिं तु पयतस्थानं गणेशस्तत सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋतेरुर्भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासु व्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यात्सहस्रारस्तु मध्यमे दन्तमाला दिनान्ते व्यान्निशि पात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो ईश्वर उवाच शृणुदेवे प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जरेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च छिद्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्रे छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके
गं बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हरित्पातो पातु मां च करद्वये उच्छिष्टाय च हृदये वह्नि बीजं तथोदरे माया बीजं तथा कट्यां द्वावोरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च मुमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातो मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातो द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातो सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं वृद्धिसिद्धिदम् एकान्ते प्रजपेन मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववर्मसुदेवेशे इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पंचमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाधूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसामवदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथ प्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्ष गणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिका गणनायकः तण्डुलाक्ष गणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्ष गणाध्यक्षो रुद्राक्ष गणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पंचाननश्चतुर्वक्त्रः षडानन गणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं तु पातु माम् अंतरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परं स्मरणाद्भूतपतित्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलेरण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भये जायते ध्रुवं सागरे च महाशीते दुर्भिक्ष्ये दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षस जे भये राक्षसी यक्षिणी क्रूरार शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत्
इति परमरहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्र रूपं पठति परम भोगैश्वर्य मोक्ष प्रदं च लभते सकल सौख्यं शक्ति पुत्र प्रसादा। श्री हरिद्रा गणेश कवचम। ईश्वर उवाच शृणु वक्ष्यामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात्। अज्ञात्वा कवचम देवी गणेशस्य मनो जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ओम आमोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचम सर्वसिद्धाख्यं सर्वविघ्न विनाशनं सर्वसिद्धिकरं साक्षात् सर्वपाप विमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःख विमोक्षणं सर्वापत्ति प्रशमनं सर्वशत्रुक्षयंकरं। ग्रहपीडा ज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचम सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्ये रसदालापैर्यत्रायुर्व्यवतामिया। श्रीवरद गणेश कवचम। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचम ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम्। ओम अस्य श्री महागणपति वज्रपञ्जर कवचस्य श्रीभैरव ऋषिः गायत्रं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्या सिद्ध्यर्थे महागणपति वज्रपञ्जर कवच पाठे विनियोगः। विघ्नेशम विश्ववन्द्यं सुविपुलयशसं लोकरक्षा प्रदक्षं साक्षात् सर्वापदाशु प्रशमन सुमतिं पार्वती प्राणसूनुं। प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम। पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डौ मोदकाशनः। द्वयमातरो मुखं पातु चाधरौ पात्वरिन्दनं दन्तान् ममेकदन्तो व्याधवक्रतुण्डोऽवताद्रसां। गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः। ओरो ममावता नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मे वतात् पृष्ठं नाभिं शङ्करनन्दनः। कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवता दूरो जानो मे पुष्पकदन्तकः। जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु। पादपृष्ठं सुन्दरो व्याद्नोपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः। शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः। विशर्मातिं तु पयतस्थानं गणेशस्तत सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः। दक्षिणे पातु संहारो नैऋतेरुर्भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः। उत्तरे मां सितासु व्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यात्सहस्रारस्तु मध्यमे दन्तमाला दिनान्ते व्यान्निशि पात्रं सदावतु। कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः। ओम ओम राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात्
श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाच भूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तम तम प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो ईश्वर उवाच शृणुदेवे प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जरेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघनाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च छिद्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं लभ्यते अथ वक्ष्यामि देवेषु कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्रे छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावोरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च मुमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं रिद्धिसिद्धिदम् एकान्ते प्रजपेन मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववर्मसु देवेशे इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः
गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पंचमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु भालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाधूर्णितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसामवदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मनमथ प्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुप्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं तु पातु माम् अंतरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परं स्मरणाद् भूतपतित्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातरमध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलेरण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भये जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षस जे भये राक्षसी यक्षिणी क्रूरार शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभते सकल सौख्यं शक्तिपुत्र प्रसादा श्रीहरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनो जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मनासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः
हारिद्रः सर्वदा पातो सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्न विनाशनं सर्वसिद्धिकरं साक्षात् सर्वपाप विमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःख विमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडा ज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्ये रसदालापैर्यत्रायुर्व्यवतामिया श्रीवरद गणेश कवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिदम् ओम अस्य श्री महागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगः विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदाशु प्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयशमनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवो मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डौ मोदकाशनः द्वैमातरो मुखं पातु चाधरौ पात्वरिन्दनं दन्तान् ममेकदन्तो व्याधवक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावता नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मे वतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवता दूरो जानो मे पुष्पकदन्तकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नोपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विशर्मातिं तु पयतस्थानं गणेशस्तत सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋतेरुर्भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासु व्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यात्सहस्रारस्तु मध्यमे दन्तमाला दिनान्ते व्यान्निशि पात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हहं रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धि स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यमक्सु कवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी।